Namaste, dear devotees. We are glad to present Hanumat Sthavanam, a great Sanskrit composition by my father, late Pandit Sri M. R. Narasimhaiah, a scholar in Kannada, Sanskrit, English, and Carnatic classical music. The composition depicts Lord Hanuman's role in Valmiki Ramayana in a brief way in the same chronological order. Though the composition can be presented as a Ragamalika, we have presented it in uniform pattern to facilitate higher reach to all devotees. Thank you. गणनाथं प्रथमतो भजेऽहं वाग्देवीं शारदां नमामि। गुरुदेवं सततं वन्देऽहं लक्ष्मीं नृसिंहदेवं वन्दे। नमाम्यहं श्रीसीतामातरं भरतलक्ष्मणशत्रुघ्नसमेतं श्रीरघुकुलसुधाब्धिचन्द्रं वन्दे वन्देऽहं श्री अञ्जनासुतम्। भज भज हनुमन्तं हे मानस, भज भज हनुमन्तं हे मानस, भज भज हनुमन्तं, भज भज हनुमन्तं, भज भज हनुमन्तं हे मानस, भज भज हनुमन्तं हे मानस। भजति न करतेजसा ज्वलन्तं, भजति न करतेजसा ज्वलन्तं, प्रभया प्रज्वलितं भगवन्तं, प्रभया प्रज्वलितं भगवन्तं, भज श्री हनुमन्तं धीमन्तं, भज श्री हनुमन्तं धीमन्तं, भज भज हनुमन्तं हे मानस, भज भज हनुमन्तं। अञ्जनासुतं वायुसुपुत्रं, अञ्जनासुतं वायुसुपुत्रं, श्रीरघुनाथ समर्पितचित्तवन्तं, श्रीरघुनाथ समर्पितचित्तवन्तं, गरुडानिलवेगं बहुतेजं, गरुडानिलवेगं बहुतेजं, भज भज हनुमन्तं मतिवन्तं, भज भज हनुमन्तं मतिवन्तं, भज भज हनुमन्तं हे मानस, भज भज हनुमन्तं। जननारभ्यादतिशक्तियुतं, जननारभ्यादतिशक्तियुतं, इनपर्यन्तं लङ्घितवन्तं, इनपर्यन्तं लङ्घितवन्तं, कपिकुलपूज्यं शास्त्रसमग्र, कपिकुलपूज्यं शास्त्रसमग्र, सुवेदित सर्वज्ञं हनुमन्तं, सुवेदित सर्वज्ञं हनुमन्तं, भज भज हनुमन्तं हे मानस, भज भज हनुमन्तं। नव नव व्याकृति पण्डितवर्यं, नव नव व्याकृति पण्डितवर्यं, चतुष्षष्टिकला सुपरिणतं, चतुष्षष्टिकला सुपरिणतम्। अणिमा गरिमा अष्टसिद्धियुत अणिमा गरिमा अष्टसिद्धियुत विशिष्टशास्त्राभिघ्नं प्राज्ञं विशिष्टशास्त्राभिघ्नं प्राज्ञं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। अनेक भाषा पाण्डित्यत्वात् अनेक भाषा पाण्डित्यत्वात् विद्वद्भाषणमण्डितनिपुणं विद्वद्भाषणमण्डितनिपुणं श्रीरघुनायक रामं मिलित्वा श्रीरघुनायक रामं मिलित्वा कपीन्द्रमैत्रीं कारितवन्तं कपीन्द्रमैत्रीं कारितवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। नयरहितवालिनोच्चाटितस्य नयरहितवालिनोच्चाटितस्य कपिवरसुग्रीवस्य हितकरं कपिवरसुग्रीवस्य हितकरं अग्रजवालिकृतापराधया अग्रजवालिकृतापराधया तस्य वध प्रेरणकरं वरं तस्य वध प्रेरणकरं वरं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। अङ्गद जाम्बव कपिदलमुख्यम् अङ्गद जाम्बव कपिदलमुख्यं सीतान्वेषणयोजितमुख्यं सीतान्वेषणयोजितमुख्यं शतयोजनवाराशिं सुखया शतयोजनवाराशिं सुखया लङ्घितधीरं गरुडसमानं लङ्घितधीरं गरुडसमानं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। आगतविघ्ननिवारणनिपुणम् आगतविघ्ननिवारणनिपुणं मैनकातिथ्यात् अतितृप्तवन्तं मैनकातिथ्यात् अतितृप्तवन्तं जित्वा सुरसा नागमातरं जित्वा सुरसा नागमातरं सिंहिकान्तु छिद्रीकृतवन्तं सिंहिकान्तु छिद्रीकृतवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। लङ्कादेवीं सुखेन जित्वा लङ्कादेवीं सुखेन जित्वा पुरप्रवेशं कारितवन्तं पुरप्रवेशं कारितवन्तं राक्षसाधिपति रावणपालित राक्षसाधिपति रावणपालित लङ्कादर्शन हर्षितहृदययुतं लङ्कादर्शन हर्षितहृदययुतं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। सीतान्वेषण काङ्क्षितवन्तं सीतान्वेषण काङ्क्षितवन्तं। गृहगृहवीक्षण विजये निरतं। गृहगृहवीक्षण विजये निरतं। रावणगृह परिवीक्षण चरणं। रावणगृह परिवीक्षण चरणं। पुष्पकविमान दर्शनचकित हनुमं। पुष्पकविमान दर्शनचकित हनुमं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। निद्रितमण्डोदरीं च दृष्ट्वा। निद्रितमण्डोदरीं च दृष्ट्वा। सा सीतेति भ्रमितमनयुतं। सा सीतेति भ्रमितमनयुतं। अचिरात् सुयोच्य सा न भवेदिति। अचिरात् सुयोच्य सा न भवेदिति। सुज्ञानात् निश्चितमतिवन्तं। सुज्ञानात् निश्चितमतिवन्तं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। सीतामाता दर्शनकाङ्क्षं। सीतामाता दर्शनकाङ्क्षं। विजितसमग्रपुरस्थलमखिलं। विजितसमग्रपुरस्थलमखिलं। अशोकनामाङ्कितवनमध्ये। अशोकनामाङ्कितवनमध्ये। शिंशपवृक्षं वीक्षितवन्तं। शिंशपवृक्षं वीक्षितवन्तं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। असुरीभिः परिवेष्टितसीताम्। असुरीभिः परिवेष्टितसीताम्। दृष्ट्वा दुःखितहृदयवन्तं। दृष्ट्वा दुःखितहृदयवन्तं। राघवकथनादर्शितसीता। राघवकथनादर्शितसीता। दर्शनमोदित हृदययुतं। दर्शनमोदित हृदययुतं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। रघुवर कपिवर मैत्री कथनात्। रघुवर कपिवर मैत्री कथनात्। सीतां मातरं मोदितवन्तं। सीतां मातरं मोदितवन्तं। सीतायै श्रीरामाभरणं। सीतायै श्रीरामाभरणं। दत्त्वा मुदितां तां कृतवन्तं। दत्त्वा मुदितां तां कृतवन्तं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। सूचितरामागमनविचारात्। सूचितरामागमनविचारात्। सीता दुःखनिवारणचतुरं। सीता दुःखनिवारणचतुरं। अशोकवनभङ्गं कृतवन्तं। अशोकवनभङ्गं कृतवन्तं। राक्षसकोटिविमर्दननिपुणं। राक्षसकोटिविमर्दननिपुणं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। विध्वंसनकृत राक्षसनिवहं। विध्वंसनकृत राक्षसनिवहं। सूदितकिङ्करा जम्बुमालिनं सूदितकिङ्करा जम्बुमालिनं निपतितसेनाध्यक्षपञ्चकं निपतितसेनाध्यक्षपञ्चकं मन्त्रिसुतान् व्यसून् कृतवन्तं मन्त्रिसुतान् व्यसून् कृतवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। अक्षकुमारशरीरं शतधा अक्षकुमारशरीरं शतधा निर्दयेन छिद्रीकृतवन्तं निर्दयेन छिद्रीकृतवन्तं इन्द्रजितेन नियोजितब्रह्मास्त्रेण इन्द्रजितेन नियोजितब्रह्मास्त्रेण निबन्धितवन्तं धृतिवन्तं निबन्धितवन्तं धृतिवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। ब्रह्मवरेण विमुक्तमहास्त्रात् ब्रह्मवरेण विमुक्तमहास्त्रात् प्रज्ञां शीघ्रं साधितवन्तं प्रज्ञां शीघ्रं साधितवन्तं रावणसन्निधि प्रापितवन्तं रावणसन्निधि प्रापितवन्तं रावणवैभवेन चकितवन्तं रावणवैभवेन चकितवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। प्रहस्तेन सह कृतवन्तं वादं प्रहस्तेन सह कृतवन्तं वादं रामपराक्रमम् अखिलं घोषयित्वा रामपराक्रमम् अखिलं घोषयित्वा उचितहितोक्त्या राक्षसेश्वरम् उचितहितोक्त्या राक्षसेश्वरम् सुनीतिवचनात् बोधितवन्तं सुनीतिवचनात् बोधितवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। रावणाज्ञाप्तमारणशिक्षां रावणाज्ञाप्तमारणशिक्षां विभीषणोक्त्या वारितवन्तं विभीषणोक्त्या वारितवन्तं दैत्येन्द्रेणाज्ञापितरीत्या दैत्येन्द्रेणाज्ञापितरीत्या अनलेनोद्दीपितलाङ्गूलवन्तं अनलेनोद्दीपितलाङ्गूलवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। पुरवीथीष्वसुरैः परिणीतं पुरवीथीष्वसुरैः परिणीतं शैतीकृतलाङ्गूलाग्निवन्तं शैतीकृतलाङ्गूलाग्निवन्तं सूदितासङ्ख्यराक्षसवृन्दं सूदितासङ्ख्यराक्षसवृन्दं रामागमन विचारं घोषितवन्तं रामागमन विचारं घोषितवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। भस्मीकृत्वा लङ्कादुर्गं भस्मीकृत्वा लङ्कादुर्गं दुःखीकृत्वा राक्षसनिवहं दुःखीकृत्वा राक्षसनिवहं रामागमनं राक्षसहननं। रामागमनं राक्षसहननं रावणनिधनं घोषितवन्तं रावणनिधनं घोषितवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। भुङ्क्ष्वा अशोकवनं निशेषं भुङ्क्ष्वा अशोकवनं निशेषं दग्ध्वा लङ्कां सुन्दरनगरं दग्ध्वा लङ्कां सुन्दरनगरं हत्वा राक्षसनिवहमसङ्ख्यं हत्वा राक्षसनिवहमसङ्ख्यं पवनसुतस्तु तोषसमग्रं पवनसुतस्तु तोषसमग्रं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। श्रीरामसतीं मुदितां कृत्वा श्रीरामसतीं मुदितां कृत्वा तस्याचूडरत्नमवाप्त्वा तस्याचूडरत्नमवाप्त्वा अपारजलधिं पुनरुल्लङ्घ्य अपारजलधिं पुनरुल्लङ्घ्य आगतवान् श्रीरामसन्निधिम् आगतवान् श्रीरामसन्निधिं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। कपिकुलमखिलं मुदितं कृत्वा कपिकुलमखिलं मुदितं कृत्वा प्राणवतीं सीतां विनिवेद्य प्राणवतीं सीतां विनिवेद्य प्रमुदितहृदयं रामं कृत्वा प्रमुदितहृदयं रामं कृत्वा तृप्तं सुग्रीवं कृतवन्तं तृप्तं सुग्रीवं कृतवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। कारितसेतुनिबन्धनचतुरं कारितसेतुनिबन्धनचतुरं वानरसैन्यसमेतं रामं वानरसैन्यसमेतं रामं लङ्कां प्रापित कार्यसाधकं लङ्कां प्रापित कार्यसाधकं रामजयाय सहायकधीरं रामजयाय सहायकधीरं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। रावण राम सुघोर संयुगे रावण राम सुघोर संयुगे सर्वसहायार्पितकृतकृत्यं सर्वसहायार्पितकृतकृत्यं इन्द्रजित कुम्भकर्ण प्रमुखान् इन्द्रजित कुम्भकर्ण प्रमुखान् गतासून् दृष्ट्वा मुदितवन्तं गतासून् दृष्ट्वा मुदितवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। इन्द्रजितेन मूर्छिते लक्ष्मणे इन्द्रजितेन मूर्छिते लक्ष्मणे जलधिं लङ्घ्य हिमाद्रिं गत्वा जलधिं लङ्घ्य हिमाद्रिं गत्वा सञ्जीविन्यादौषधशैलं सञ्जीविन्यादौषधशैलम् अपारशौर्यात् प्रापितवन्तम् अपारशौर्यात् प्रापितवन्तं भज भज हनुमन्तं। हे मानस भज भज हनुमन्तम्। सञ्जीवितं लक्ष्मणं च दृष्ट्वा सञ्जीवितं लक्ष्मणं च दृष्ट्वा मोदितवन्तं रामं कृत्वा मोदितवन्तं रामं कृत्वा मानवदानव घोरे समरे मानवदानव घोरे समरे राक्षसमारण यज्ञसाधकं राक्षसमारण यज्ञसाधकं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। ऋषिणा अगस्त्येनोपदिष्ट ऋषिणा अगस्त्येनोपदिष्ट सौरमन्त्रप्रभावात् समरे सौरमन्त्रप्रभावात् समरे घोरे रावण मारण होमे घोरे रावण मारण होमे साधित राम जयाय सहायकं साधित राम जयाय सहायकं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। विभीषणं राजानं कृत्वा विभीषणं राजानं कृत्वा अग्निपरीक्षित सीतां प्राप्त्वा अग्निपरीक्षित सीतां प्राप्त्वा सर्वैर्देवैः श्लाघितरामं सर्वैर्देवैः श्लाघितरामं तैर्वरमखिलं स्वीकृतरामं तैर्वरमखिलं स्वीकृतरामं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। विमानमण्डित दशरथराज्ञा विमानमण्डित दशरथराज्ञा आशीर्वदितं प्रमुदितहृदयम् आशीर्वदितं प्रमुदितहृदयम् सुविजितविजयं रामं दृष्ट्वा सुविजितविजयं रामं दृष्ट्वा बाष्पपूरितनेत्रं भक्तं बाष्पपूरितनेत्रं भक्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। भरद्वाजातिथ्यात् प्रमुदितं भरद्वाजातिथ्यात् प्रमुदितं भरतसौख्याय प्रेषितवन्तं भरतसौख्याय प्रेषितवन्तं वार्तां रामागमनविचारं वार्तां रामागमनविचारं भरतयार्पित रघुकुलदूतं भरतयार्पित रघुकुलदूतं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। रामायार्पित पादुकराज्यात् रामायार्पित पादुकराज्यात् रामाभ्युदयात् प्रमुदितहृदयं रामाभ्युदयात् प्रमुदितहृदयं रामाभिषेक कार्यासक्तं रामाभिषेक कार्यासक्तं सीतार्पितमालालङ्कृतवन्तं सीतार्पितमालालङ्कृतवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। रामानुग्रहेण दत्तं रामानुग्रहेण दत्तं चिरजीवित्वं स्वीकृतवन्तं चिरजीवित्वं स्वीकृतवन्तं। आगामी ब्रह्मेत्यभिवदितम् आगामी ब्रह्मेत्यभिवदितम् पार्थरथध्वज निलयं सदयं पार्थरथध्वज निलयं सदयं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। प्राज्ञं जितेन्द्रियं च वाग्मिं प्राज्ञं जितेन्द्रियं च वाग्मिं लक्ष्मणप्राणदातं दान्तं लक्ष्मणप्राणदातं दान्तं भरतशत्रुघ्नविभीषणमित्रं भरतशत्रुघ्नविभीषणमित्रं राक्षसमारण यज्ञसाधकं राक्षसमारण यज्ञसाधकं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। शौर्ये धैर्ये दाक्ष्ये ज्ञाने शौर्ये धैर्ये दाक्ष्ये ज्ञाने चातुर्ये सौशील्ये वीर्ये चातुर्ये सौशील्ये वीर्ये मानवदानव देवगणेषु मानवदानव देवगणेषु न कोऽपि हनुमत् समानसाध्यः न कोऽपि हनुमत् समानसाध्यः भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। काञ्चनाद्रीव रञ्जितदेहेन काञ्चनाद्रीव रञ्जितदेहेन देवर्षिव विवर्जितमोहेन देवर्षिव विवर्जितमोहेन स्वशक्तिविषये निस्सन्देहेन स्वशक्तिविषये निस्सन्देहेन रामग्रामे निवसितगेहवन्तं रामग्रामे निवसितगेहवन्तं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। कर्णाटकभूवलये जातं कर्णाटकभूवलये जातं ग्रामग्रामे पूजितवन्तं ग्रामग्रामे पूजितवन्तं सर्वसुहृज्जनपालननिरतं सर्वसुहृज्जनपालननिरतं मुळुकुण्टे ते ग्रामनिवसितं मुळुकुण्टे ते ग्रामनिवसितं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। सज्जन रामा भट्टसुतश्री सज्जन रामा भट्टसुतश्री पण्डित नरसिंहेन वन्दितं पण्डित नरसिंहेन वन्दितं भक्तजनार्तिहरं भगवन्तं भक्तजनार्तिहरं भगवन्तं श्रीरामे अनिशं जपनिरतं श्रीरामे अनिशं जपनिरतं भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। सविनयपूर्वकमहं प्रार्थये सविनयपूर्वकमहं प्रार्थये विदुषां सर्वान् क्षन्तुं दोषान् विदुषां सर्वान् क्षन्तुं दोषान् सदयतया प्रीत्या स्वीकृत्वा सदयतया प्रीत्या स्वीकृत्वा दोषगणान् परायितुं सर्वान् दोषगणान् परायितुं सर्वान् भज। भज हनुमतं हे मानस भज भज हनुमतम्। मत्कृत हनुमत्स्तवनमिति कृतिं मत्कृत हनुमत्स्तवनमिति कृतिं विदुषामवगाहनायार्पये विदुषामवगाहनायार्पये उदारमनसा स्वीकुर्वन्तीति उदारमनसा स्वीकुर्वन्तीति विनयतया प्रार्थयेऽहं सर्वान् विनयतया प्रार्थयेऽहं सर्वान्। भज भज हनुमतं हे मानस भज भज हनुमतम्। श्रीहनुमन्तं राघवभक्तं श्रीहनुमन्तं राघवभक्तं सुदयः सर्वे भजन्त्वनुदिनं सुदयः सर्वे भजन्त्वनुदिनं भगवता तेन दत्तवरेभ्यः भगवता तेन दत्तवरेभ्यः आरोग्यदीर्घायुषा भवन्तु आरोग्यदीर्घायुषा भवन्तु। भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। जात्यासौ केवलः कपिरासीत् जात्यासौ केवलः कपिरासीत् भक्त्याधिक्यात् कार्यपटुत्वात् भक्त्याधिक्यात् कार्यपटुत्वात् दैवत्वमेव प्राप्तवानसौ दैवत्वमेव प्राप्तवानसौ अतर्वयं तं भजाम भक्त्या अतर्वयं तं भजाम भक्त्या। भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। वायुसुपुत्रं सर्वत्र स्थित वायुसुपुत्रं सर्वत्र स्थित श्रीरामार्पित शाश्वतचित्तं श्रीरामार्पित शाश्वतचित्तं वज्रशरीरं बहुबलयुक्तं वज्रशरीरं बहुबलयुक्तं राक्षसशत्रुं सज्जनमित्रं राक्षसशत्रुं सज्जनमित्रं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। अतिसूक्ष्मतनुम् अद्भुतरूपवन्तम् अतिसूक्ष्मतनुम् अद्भुतरूपवन्तम् अङ्गदेन सह रचितचमूपम् अङ्गदेन सह रचितचमूपम् बाल्ये मुनिभिः शप्तवन्तं बाल्ये मुनिभिः शप्तवन्तं दुःखितजनाय परितापयुतं दुःखितजनाय परितापयुतं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। राक्षसवृन्दनिमर्दनकालं राक्षसवृन्दनिमर्दनकालम् अञ्जनादेव्याः प्रियबालम् अञ्जनादेव्याः प्रियबालम् अन्यसहाये विशालहृदयम् अन्यसहाये विशालहृदयम् सीतादत्त मणिमालायुतं सीतादत्त मणिमालायुतं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तम्। हनुमत्स्तवनम् इदं रचयित्वा हनुमत्स्तवनम् इदं रचयित्वा सुरागसंयोजनं च कृत्वा। कृत्वा सुरागसंयोजन च कृत्वा। पण्डित नरसिंह अहं भक्त्या। पण्डित नरसिंह अहं भक्त्या। समर्पये भवतां हस्तेषु। समर्पये भवतां हस्तेषु। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। हनुमत्स्तवनं गायनयोग्यं। हनुमत्स्तवनं गायनयोग्यं। रचितचतुर्मात्रागणयुक्तं। रचितचतुर्मात्रागणयुक्तं। पादान्त्ये द्वितीयायुक्तं। पादान्त्ये द्वितीयायुक्तं। श्रीरामप्रिय भक्तस्तोत्रं। श्रीरामप्रिय भक्तस्तोत्रं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। अभोगी मोहन मध्यमावती। अभोगी मोहन मध्यमावती। श्रीरञ्जनी काम्भोजी अठाणा। श्रीरञ्जनी काम्भोजी अठाणा। श्रीरागनाट कुन्तलवरळि च। श्रीरागनाट कुन्तलवरळि च। तोडिमुखारीष्वपि गायन्तो। तोडिमुखारीष्वपि गायन्तो। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। भवतु सुवृष्टिः काले काले। भवतु सुवृष्टिः काले काले। सस्यवती च पृथ्वी भवतु। सस्यवती च पृथ्वी भवतु। अनामया सर्वे भवन्तु। अनामया सर्वे भवन्तु। शरदशतं सर्वे जीवन्तु। शरदशतं सर्वे जीवन्तु। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। मङ्गलं भवतु रामाय। मङ्गलं भवतु रामाय। सीतालक्ष्मणयुताय च। सीतालक्ष्मणयुताय च। मङ्गलं हनुमन्ताय। मङ्गलं हनुमन्ताय। भक्तेभ्यः सर्वमङ्गलं। भक्तेभ्यः सर्वमङ्गलं। भज भज हनुमन्तं हे मानस भज भज हनुमन्तं। भज भज हनुमन्तं। भज भज हनुमन्तं।